श्रीरामस्तोत्रम्। अहल्योवाच। अहो कृतार्थास्मि जगन्निवासते पादाब्जसंलग्नरजः कणादहम् स्पृशामि यत्पद्मजशङ्करादिभिः विमृग्यते रन्धितमानसैः सदा। अहो विचित्रं तव रामचेष्टितं मनुष्यभावेन विमोहितं जगत् चलस्य जस्रं चरणादिवर्जितः सम्पूर्ण आनन्दमयोतिमायिकः। यत्पादपङ्कजपरागपवित्रगात्रा भागीरथी भवविरिञ्चि मुखान् पुनाति साक्षात् स एव मम दृग्विषयो यदास्ते किं वर्ण्यते मम पुराकृतभागधेयम्। मर्त्यावतारे मनुजाकृतिं हरिं रामाभिधेयं रमणीयदेहिनं धनुर्धरं पद्मविशाललोचनं भजामि नित्यं न परान् भजिष्ये। यत्पादपङ्कजरजःश्रुतिभिर्विमृग्यं यन्नाभिपङ्कजभवः कमलासनश्च यन्नामसाररसिको भगवान् पुरारिः तं रामचन्द्रम् अनिशं हृदि भावयामि। यस्यावतारचरितानि विरिञ्चि लोके गायन्ति नारदमुखा भवपद्मजाद्याः आनन्दजाश्रुपरिषिक्तकुचाग्रसीमा वागीश्वरी च तमहं शरणं प्रपद्ये। सोऽयं परात्मा पुरुषः पुराण एकः स्वयं ज्योतिरनन्त आद्यः मायातनुं लोकविमोहनीयाम् धत्ते परानुग्रह एष रामः। अयं हि विश्वोद्भवसंयमानाम् एकस्वमायागुणबिम्बितो यः विरिञ्चि विष्ण्वीश्वरनामभेदान् धत्ते स्वतन्त्रः परिपूर्ण आत्मा। नमोऽस्तु ते राम तवाङ्घ्रिपङ्कजं श्रियाधृतं वक्षसि लालितं प्रियात् आक्रान्तमेकेन जगत्त्रयं पुरा ध्येयं मुनीन्द्रैरभिमानवर्जितैः। जगतामादिभूतस्त्वं जगत्त्वं जगदाश्रयः सर्वभूतेष्वसंयुक्त एको भाति भवान् परः। ओङ्कारवाच्यस्त्वं रामवाचामविषयः पुमान् वाच्यवाचकभेदेन भवानेव जगन्मयः। कार्यकारणकर्तृत्व फलसाधनभेदतः एको विभासि रामत्वं मायया बहुरूपया। त्वन्माया मोहितधियः त्वां न जानन्ति तत्त्वतः मानुषं त्वाभिमन्यन्ते मायिनं परमेश्वरम्। आकाशवत्त्वं सर्वत्र बहिरन्तर्गतो मलः असङ्गो ह्यचलो नित्यः शुद्धो बद्धः सदव्ययः। योषिन्मूढाहमज्ञाते तत्त्वं जाने कथं विभो तस्मात्ते शतशो राम नमस्कुर्यामनन्यधीः। देव मे यत्र कुत्रापि स्थिताया अपि सर्वदा त्वत्पादकमले सक्ता भक्तिरेव सदास्तु मे। नमस्ते पुरुषाध्यक्ष। नमस्ते भक्तवत्सल। नमस्तेऽस्तु हृषीकेश नारायण नमोऽस्तु ते। भवभयहरमेकं भानुकोटिप्रकाशम् करधृतशरचापं कालमेघावभासम् कनकरुचिरवस्त्रं रत्नवत्कुण्डलाढ्यम् कमलविशदनेत्रं सानुजं राममीडे। स्तुत्वैवं पुरुषं साक्षात् राघवं पुरतस्थितम् परिक्रम्य प्रणम्याशु सानुज्ञाता ययौ पतिम्। अहल्यया कृतं स्तोत्रं यः पठेत् भक्तिसंयुतः समुच्यतेऽखिलैः पापैः परं ब्रह्माधिगच्छति। पुत्राद्यर्थे पठेद्भक्त्या रामं हृदि निधाय च संवत्सरेण लभते वन्ध्या अपि सुपुत्रकम्। सर्वान् कामान् अवाप्नोति रामचन्द्रप्रसादतः। ब्रह्मघ्नो गुरुतल्पगोऽपि सुरापोऽपि वा मातृभ्रातृविहिंसकोऽपि सततं भोगैकबद्धातुरः। नित्यं स्तोत्रमिदं जपन् रघुपतिं भक्त्या हृदिस्थं स्मरन् ध्यायन्मुक्तिमुपैति किं पुनरसौ स्वाचारयुक्तो नरः। श्रीरामस्तोत्रम्। अहल्योवाच। अहो कृतार्थास्मि जगन्निवासते पादाब्जसंलग्नरजः कणादहम् स्पृशामि यत्पद्मजशङ्करादिभिः विमृग्यते रन्धितमानसैः सदा। अहो विचित्रं तव रामचेष्टितं मनुष्यभावेन विमोहितं जगत् चलस्य जस्रं चरणादिवर्जितः सम्पूर्ण आनन्दमयोतिमायिकः। यत्पादपङ्कजपरागपवित्रगात्रा भागीरथी भवविरिञ्चिमुखान् पुनाति साक्षात् स एव मम दृग्विषयो यदास्ते किं वर्ण्यते मम पुराकृतभागधेयम्। मर्त्यावतारे मनुजाकृतिं हरिं रामाभिधेयं रमणीयदेहिनं धनुर्धरं पद्मविशाललोचनं भजामि नित्यं न परान् भजिष्ये। यत्पादपङ्कजरजःश्रुतिभिर्विमृग्यं यन्नाभिपङ्कजभवः कमलासनश्च यन्नामसाररसिको भगवान् पुरारिः तं रामचन्द्रम् अनिशं हृदि भावयामि। यस्यावतारचरितानि विरिञ्चि लोके गायन्ति नारदमुखा भवपद्मजाद्याः आनन्दजाश्रुपरिषिक्तकुचाग्रसीमा वागीश्वरी च तमहं शरणं प्रपद्ये। सोऽयं परात्मा पुरुषः पुराण एकः स्वयं ज्योतिरनन्त आद्यः मायातनुं लोकविमोहनीयाम् धत्ते परानुग्रह एष रामः। अयं हि विश्वोद्भवसंयमानाम् एकस्वमायागुणबिम्बितो यः विरिञ्चि विष्ण्वीश्वरनामभेदान् धत्ते स्वतन्त्रः परिपूर्ण आत्मा। नमोऽस्तु ते राम तवाङ्घ्रिपङ्कजम् श्रियाधृतं वक्षसि लालितं प्रियात्। आक्रान्तमेकेन जगत्त्रयं पुरा ध्येयं मुनीन्द्रैरभिमानवर्जितैः। जगतामादिभूतस्त्वं जगत्त्वं जगदाश्रयः सर्वभूतेष्वसंयुक्त एको भाति भवान् परः। ओङ्कारवाच्यस्त्वं रामवाचामविषयः पुमान् वाच्यवाचकभेदेन भवानेव जगन्मयः। कार्यकारणकर्तृत्व फलसाधनभेदतः एको विभासि रामत्वं मायया बहुरूपया। त्वन्माया मोहितधियः त्वां न जानन्ति तत्त्वतः मानुषं त्वाभिमन्यन्ते मायिनं परमेश्वरम्। आकाशवत्त्वं सर्वत्र बहिरन्तर्गतो मलः असङ्गो ह्यचलो नित्यः शुद्धो बद्धः सदव्ययः। योषिन्मूढाहमज्ञाते तत्त्वं जाने कथं विभो तस्मात्ते शतशो राम नमस्कुर्यामनन्यधीः। देव मे यत्र कुत्रापि स्थिताया अपि सर्वदा त्वत्पादकमले सक्ता भक्तिरेव सदास्तु मे। नमस्ते पुरुषाध्यक्ष नमस्ते भक्तवत्सल नमस्तेऽस्तु हृषीकेश नारायण नमोऽस्तु ते। भवभयहरमेकं भानुकोटिप्रकाशं करधृतशरचापं कालमेघावभासं कनकरुचिरवस्त्रं रत्नवत्कुण्डलाढ्यं कमलविशदनेत्रं सानुजं राममीडे। स्तुत्वैवं पुरुषं साक्षात् राघवं पुरतस्थितं परिक्रम्य प्रणम्याशु सानुज्ञाता ययौ पतिम्। अहल्यया कृतं स्तोत्रं यः पठेत् भक्तिसंयुतः समुच्यतेऽखिलैः पापैः परं ब्रह्माधिगच्छति। पुत्राद्यर्थे पठेद्भक्त्या रामं हृदि निधाय च संवत्सरेण लभते वन्ध्या अपि सुपुत्रकम्। सर्वान् कामान् अवाप्नोति रामचन्द्रप्रसादतः। ब्रह्मघ्नो गुरुतल्पगोऽपि पुरुषस्तेयी सुरापोऽपि वा मातृभ्रातृविहिंसकोऽपि सततं भोगैकबद्धातुरः। नित्यं स्तोत्रमिदं जपन् रघुपतिं भक्त्या हृदिस्थं स्मरन् ध्यायन्मुक्तिमुपैति किं पुनरसौ स्वाचारयुक्तो नरः।